नमस्काराः बन्धवः सिद्धान्तकौमुद्याः भुवादिप्रकरणपाठे अद्य पञ्चदशाधिकद्विशततमे भवतां सर्वेषां स्वागतम् अस्ति। विगते पाठे यजधातोः वपधातोश्च रूपाणि सर्वेषु लकारेषु निगदितानि। ततः अग्रे वह प्रापणे इत्यारभ्य रूपाणि निगदितुं प्रयत्यन्ते। वह धातुः हकारान्तः अनिट् प्रापणे अर्थे वर्तते। एकस्मात् स्थानात् स्थानान्तरं प्रति नयनं वस्तुनो वा प्राणिनो वा नयनं प्रापणं भवति। अजां ग्रामं नयति हरति कर्षति वहति वा। वहति अर्थात् प्रापयति। स एव अर्थः नयति इत्यादेः अपि। स्वरितेत वर्तते वहत्यन्ताः स्वरितेतः। स्वरितेत्वात् परस्मैपदे च आत्मनेपदे च रूपाणि भवन्ति। सार्वधातुकेषु लकारेषु लटि तिपि शपि रूपाणि सिद्ध्यन्ति। तेन लटि लकारे परस्मैपदे वहति वहतः वहन्ति वहसि वहथः वहथ वहामि वहावः वहामः इति रूपाणि। आत्मनेपदे वहते वहन्ते वहेते वहन्ते वहसे वहेथे वहध्वे वहे वहावहे वहामहे। लिटि तिपि शिपि मिपि अकित्सु प्रत्ययेषु अभ्यासे संप्रसारणं भविष्यति। लिटि अभ्यासस्योभयेषाम् इत्यनेन। कित्सु प्रत्ययेषु अर्थात् द्विवचने बहुवचने च परस्मैपदे पूर्वं संप्रसारणं भविष्यति। द्वित्वं बाधित्वा विप्रतिषेधेन पश्चात् पुनः प्रसंग विज्ञान परिभाषया द्वित्वमपि भविष्यति। तेन लिटि लकारे परस्मैपदे प्रथम पुरुषैक वचने वह धातोः लिटि तिपि णलि वह अ धातोर्द्वित्वे वह वह अ हलादिशेषे वह अ। अत्र अकित् अस्ति णल् तस्मिन् परे अभ्यासे यः वकारः तस्य लिट्यभ्यासस्योभयेषाम् इत्यनेन संप्रसारणं भवति। वकारस्य स्थाने उकारः संप्रसारणाच्च इति पूर्वरूपं भवति। उ वह अ णलः णित्वात् उपधायाः अकारस्य वृद्धिर्भवति। रूपं जायते उवाह। द्विवचने बहुवचने च पूर्वं वचि स्वपि यजादीनां किति इति संप्रसारणं भवति। वकारस्य उकारः संप्रसारणाच्च इति पूर्वरूपम्। उह इति धातुरूपं जायते तस्य द्वित्वं भवति। उह उह अतुस् उह उह उस्। तत्र हलादिशेषे कृते अब किं रूपं जायते उह अतुस्। उभयोः उकारयोः सवर्णदीर्घे उह अतुस् सम्मेलने उहतुस् ऋत्वे विसर्गे उहतुः। तेन रूपाणि जातानि उवाह उहतुः उहुः। मध्यम पुरुषैक वचने थल अकित् वर्तते। धातुः अनिट् अस्ति। अतः थलि भारद्वाज नियमेन इडागमो भवति विकल्पेन। इडागम पक्षे
उवहिथ इति रूपं भवति, अभ्यासे संप्रसारणं भवति। इडागमा भावे किं रूपम् अस्ति? उवहथ। अत्र प्रक्रिया वक्तव्या। वह धातोः हकारस्य होढः इति ढत्वं भविष्यति। उ वढ थ ढकारः वर्तते झष्, अतः झषस्तथोर्ध्वोधः इति सूत्रेण ढकारात् परस्य थकारस्य धकारादेशो भवति। किं रूपं जातम्? उ वढ ध ढकारयोगे धकारस्य ष्टुत्वेन ढकारादेशो भवति। किं रूपं भवति? उ वढ ढ ढोढे लोपः। ढकारे परे पूर्वस्य ढकारस्य लोपो भवति। अत्र ढकारद्वयम् अस्ति। धातोः अन्त्यः अवयवः ढकारः, प्रत्ययावयवश्च ढकारः। तो प्रत्ययावयवे ढकारे परे धात्ववयव ढकारस्य लोपो भवति। लोपे कृते किं रूपं जातम्? उ व ढ ढ्रलोपे पूर्वस्य दीर्घोण इत्यनेन ढकारलोप निमित्ते ढकारे परे पूर्वस्य अणः अकारस्य दीर्घादेशः प्राप्तः। ढकार रेफ लोप निमित्तयोः ढकार रेफयोः परतः पूर्वस्य अणो दीर्घो भवति। ढकार लोप निमित्तः ढकार निमित्तं ढकार लोप निमित्तं ढकारो वर्तते। तस्मिन् परे पूर्वस्य अणः अकारस्य दीर्घादेशः प्राप्तः। तं बाधित्वा सहि वहोरोदवर्णस्य इति सूत्रेण सहि वहोः धात्वोः अवर्णस्य ढकारलोप निमित्ते ढकारे परे ओकारादेशो भवति। अत्र वह धातुः वर्तते, तस्य अकारः वर्तते। तस्य अकारस्य स्थाने ढकारलोप निमित्ते ढकारे परे ओत्वं भवति, ओकारादेशो भवति। व इत्यत्र यः वकारोत्तरवर्ती अकारः, तस्य अकारस्य स्थाने ओकारः आदेशो जायते। तेन किं रूपं जातम्? उवोढ इति द्वितीयं रूपम्। अग्रे द्विवचने उहथुः, बहुवचने ऊह, उत्तम पुरुषे उवाह, उवह, उहिव, उहिमा। एतानि रूपाणि परस्मैपदे उक्तानि। आत्मनेपदे सर्वे प्रत्ययाः कितः सन्ति, अतः सर्वेषु प्रत्ययेषु संप्रसारणं कृत्वा ततो द्वित्वं भवति। हलादिशेषे कृते सवर्ण दीर्घो भवति। प्रत्यय योगेन रूपाणि जायन्ते। ऊहे, ऊहाते, ऊहिरे, ऊहिषे, ऊहाथे, ऊहिध्वे, ऊहिढ्वे। इन वर्तते हकारः, तस्मात् परः वर्तते इट्। विभाषेटः इत्यनेन ढत्वं भवति विकल्पेन द्वेधकारस्य। ऊहिढ्वे, ऊहिध्वे इति रूपद्वयम्। उत्तम पुरुषे ऊहे, ऊहि ऊहिवहे, ऊहिमहे। एवं प्रकारेण लिटि रूपाणि उक्तानि। अत्र उवाह इति प्रथम पुरुषैक वचने रूपम् उक्तम्। उवहिथ इति मध्यम पुरुषैक वचने सहि बहोरोदवर्णस्य इति सूत्रं स्मारितम्। इडागमा भावपक्षे उबोढ इति रूपम् अपि उक्तम्। आत्मनेपदे ऊहे इति रूपम् एकं रूपम् उक्तम्। अग्रे लुटि लकारे तथैव रूपसिद्धिर्भविष्यति। यथा इडागमा भावे लिटि लकारे मध्यम पुरुषैक वचने उबोढ इति रूप सिद्धिः कृता। तासह इडागम निषेधे वह ता इति रूपं वर्तते। आकारस्य ढत्वं बढ़ता
ढकारात् परस्य तकारस्य धत्वं बढ़धा, ढकार योगे धकारस्य ष्टुत्वं वढढा, पूर्व ढकार लोपः वढा, सही बहो रोद वर्णस्य इति दीर्घादेशं बाधित्वा ओकारादेशः। किं रूपं जातं? वोढा। परस्मैपदे वोढा वोढारौ वोढारः, वोढासी वोढास्थः वोढास्थ, वोढास्मि वोढास्वः वोढास्मः। आत्मनेपदे वोढा वोढारौ वोढारः, वोढासे वोढासाथे वोढाध्वे, वोढाहे वोढास्वहे वोढास्महे। लृटि स्यस्य इडागम निषेध है, वह स्य ति इति वर्तते, हकारस्य वोढा इति धत्वं वढ स्य ति, ढकारस्य स्थाने षढोः कहसि इति सकारे परे ककारादेशः। वक् स्य ति, ककारात् परस्य सकारस्य आदेश प्रत्यययोः इति षत्वं, कषयोर्योगे क्ष इति रूपं, तेन रूपाणि भवन्ति। परस्मैपदे वक्ष्यति वक्ष्यतः वक्ष्यन्ति, वक्ष्यसि वक्ष्यथः वक्ष्यथ, वक्ष्यामि वक्ष्यावः वक्ष्यामः। आत्मनेपदे वक्ष्यते वक्ष्येते वक्ष्यन्ते, वक्ष्यसे वक्ष्येते वक्ष्यध्वे, वक्ष्ये वक्ष्यावहे वक्ष्यामहे। वह धातोः अपि लृटि लकारे एतानि रूपाणि भवन्ति परस्मैपदे, वक्ष्यति इत्यादीनि। अन्यस्य कस्य धातोः इमानि रूपाणि भवन्ति? अन्यस्यापि धातोः भवन्ति। कस्य धातोः? वच परिभाषणे, वच धातोः अपि वक्ष्यति। वक्ष्यति अर्थात कथयिष्यति, वदिष्यति। वह धातोः अपि वक्ष्यति अर्थात नेष्यति, प्रापयिष्यति। लृटि रूपाणि उक्तानि। लोटि वहतु वहतात वहतां वहन्तु, वह वहतात वहतं वहत, वहानि वहाव वहाम। आत्मनेपदे वहतां वहेतां वहन्तां, वहस्व वहेतां वहध्वं, वहै वहावहै वहामहै। लङि परस्मैपदे अवहत अवहतां अवहन्, अवहः अवहतं अवहत, अवहम अवहाव अवहाम। आत्मनेपदे अवहत अवहेताम अवहन्त, अवहथाः अवहेताम अवहध्वं, अवहे अवहावहि अवहामहि। विधिलिंगी परस्मैपदे वहेत वहेतां वहेयुः, वहेः वहेतं वहेत, वहेयं वहेव वहेम। आत्मनेपदे वहेत वहेयातां वहेरन्, वहेथाः वहेयाथां वहेध्वं, वहेय वहेवहि वहेमहि। अग्रे आशीर्लिंगी। आशीर्लिंगी परस्मैपदे या सुट्कित वर्तते, अतः तस्मिन् परे धातोः संप्रसारणं भवति। वचिस्वपि यजादीनां किति इति सूत्रे संप्रसारणे वकारस्य उकारादेशो भवति, संप्रसारणाच्च इति पूर्वरूपे उह इति धातुरूपं जायते। रूपाणि भवन्ति उहियात् उहियास्ताम् उहियासुः, उहियाः उहियास्तम् उहियास्त, उहियासम् उहियास्व उहियास्म। आत्मनेपदे तु कित् नास्ति प्रत्ययः, अतः तत्र संप्रसारणं नास्ति। वह सी स त, हकारस्य होढा इति ढत्वं, ढकारस्य षढोः कहसि इति कत्वं, ककारात् परस्य
सियुटः सकारस्य षत्वं कषयोः योगे क्ष इति रूपं। सियुटः परस्य सुटः सकारस्य आदेश प्रत्ययोः इति षत्वं षकार योगे तकारस्य ष्टुत्वं किं रूपं जातं वक्षिष्ट वक्षीयास्तां वक्षीरन् वक्षिष्ठाः वक्षीयास्थां वक्षीध्वं वक्षीय वक्षीवहि वक्षीमहि। लुङि लकारे परस्मैपदे सिचः इदागम निषेधे धातोः उपधायाः अकारस्य हलन्तलक्षणायां वृद्धौ अवाह सीत् इति रूपम् अस्ति। अकारस्य ढत्वम् अवाढ सीत् ढकारस्य कत्वम् अवाक् सीत् ककारात् परस्य सकारस्य षत्वं कषयोः योगे क्षत्वं किं रूपं जातम् अवाक्षीत्। एक वचने द्विवचने तामी एवं मध्यम पुरुष द्विवचने तमी मध्यम पुरुष बहुवचने ते। एषु प्रत्ययेषु सकारलोपो भविष्यति झलो झलि सकारलोपे कृते किं रूपं जातम् अवाहताम् अवाहतम् अवाहत अकारस्य होढा इति ढत्वम् अबाढताम् ढकारात् परस्य तकारस्य झषस्तथोर्धोधा इति धत्वम् धकारस्य ढकारयोगे ष्टुत्वम् अवाढढाम् पूर्वढकारस्य डोढे लोपः इति लोपः अवाढाम्। वा इत्यत्र यः अवर्णः आकार आकारस्यापि भवति अतएव अवर्णस्य इत्युक्तं सहि बहोरोदवर्णस्य अवर्णः इति पदेन सर्वे आकाराः गृह्यन्ते यथा ह्रस्वः तथैव दीर्घः दीर्घस्यापि आकारस्य ओत्वं भवति। आकारस्य ओत्वे किं रूपं जातम् अवोढाम् मध्यम पुरुष द्विवचने अवोढम् मध्यम पुरुष बहुवचने अवोढ। एतेषु त्रिषु प्रत्ययेषु सकारः लुप्यते तत्र एतानि रूपाणि भवन्ति। यत्र सकारः अस्ति तत्र प्रथम पुरुषैकवचने यथा रूपं तथा रूपं भवति। तेन परस्मैपदे लुङि लकारे रूपाणि जातानि अवाक्षीत् अवोढाम् अवाक्षुः अवाक्षीः अवोढम् अवोढ अवाक्षम् अवाक्षुव अवाक्ष्म। आत्मनेपदे कुत्र कुत्र सकारलोपो भवति सकारलोपः कुत्र भवति प्रथम पुरुषैकवचने त प्रत्यये परे मध्यम पुरुषैकवचने थासी प्रत्यये परे मध्यम पुरुष बहुवचने ध्वमि परे च। तत्र यत्र यत्र शकारलोपः तत्र तत्र शैव प्रक्रिया हस्य ढत्वं ढकारात् परस्य तकारस्य थकारस्य वा धत्वं धकारस्य ष्टुत्वं ढोढे लोपः इति पूर्वढकार लोपः सहि बहोरोदवर्णस्य इति अकारस्य ओत्वं। तेन आत्मनेपदे लुङि लकारे रूपाणि भवन्ति अवोढ अवक्षाताम् अवक्षत अवोढाः अवक्षाताम् अवोढ्वम् अवक्षि अवक्षुवहि अवक्ष्महि। इदं स्मरणीयं यत् कुत्र कुत्र सकारलोपो भवति यत्र यत्र सकारलोपः तत्र तत्र वोढ इति रूपं जायते यत्र शकारः अस्ति तत्र तत्र वक्ष इति रूपम्। लुङि लकारे उभयोरपि पदयोः रूपाणि उक्तानि। अग्रे लृङि लकारे परस्मैपदे अवक्ष्यत् अवक्ष्यताम् अवक्ष्यन् अवक्ष्यः अवक्ष्यतम् अवक्ष्यत
अवक्ष्यम अवक्ष्याव अवक्ष्याम। आत्मनेपदे अवक्ष्यत अवक्ष्येताम अवक्ष्यन्त अवक्ष्यथा अवक्ष्येताम अवक्ष्यध्वम अवक्ष्ये अवक्ष्यावहि अवक्ष्यामहि। एवं वह धातोः द्वयोरपि पदयोः सर्वाणि रूपाणि निगदितानि। अत्र कानिचन रूपाणि लिखितानि। लिटि लकारे उबोध इति मध्यम पुरुषैकवचने थलि इडभावे रूपम। ऊहे इति आत्मनेपदे लिटि लकारे एकम रूपम। लुटि बोधा लिटि वक्ष्यति एकमेव रूपम लिखितम्। अग्रे लुङि लकारे परस्मैपदे अवाक्षित अबोधाम अवाक्षुः इति प्रथम पुरुषे त्रिषु वचनेषु रूपम् उक्तम्। अग्रे अबोध अवक्षाताम अवक्षत आत्मनेपदे प्रथम पुरुषे त्रिषु वचनेषु रूपाणि उक्तानि। अग्रे अबोधाः अबोध्वम मध्यम पुरुषे एक वचने अबोधाः इति रूपम बहुवचने अबोध्वम इति रूपम। अन्यानि अपि रूपाणि अस्माभिरुक्तानि एव। एतावत् पर्यन्तं स्वरितेतः धातवः आसन् उभयपदिनः। अग्रे वस धातुः वर्तते। वस निवासे, निवासे अर्थे वस धातु। अयं परस्मैपदी वर्तते। नास्ति अनुदात्तेत्, नास्ति स्वरितेत्, नापि ङित्, नापि ङित्। तस्मात् शेषात् कर्तरि परस्मैपदम्। वस धातोः लटि लकारे लटिति पिषपि वसति वसतः वसन्ति वससि वसथः वसथ वसामि वसावः वसामः। उन्नत पयोधरं वीक्ष्य यदि वससि तद वस वससि। लटि लकारे मध्यम पुरुषैकवचने वस। लोटि लकारे मध्यम पुरुषैकवचने रूपमस्ति। एकत्रैव द्वयोः लकारयोः रूपद्वयं वर्तते। लटि रूपाणि उक्तानि। लिटि वस धातोः लिटि तिपि णलि वस अ धातोर्द्वित्वे वस वस अ हलादिशेषे व वस अ। अभ्यासे वकारस्य संप्रसारणं करणीयं। केन सूत्रेण? लिट्यभ्यासस्योभयेषाम्। अभ्यासे वकारस्य संप्रसारणम् उकार संप्रसारणाच्च इति पूर्वरूपम्। णलि उपधायाः अकारस्य वृद्धिः किं रूपं जातम्? उवास। एवमेव सिपि जित्वानन्तरम् अभ्यासे संप्रसारणे भारद्वाज नियमेन इड् विकल्पे इडागम पक्षे उवसिथ इडागमा भावे उवस्थ। उत्तम पुरुषैक वचने णलः अणित्व पक्षे उवास अणित्वाभाव पक्षे उवस। अन्येषु प्रत्ययेषु कित्सु पूर्वं संप्रसारणं। वस इत्यस्य संप्रसारणे कृते संप्रसारणाच्च इति पूर्वरूपे उस् इति धातुरूपं जायते। ततः द्वित्वे हलादिशेषे सवर्णदीर्घे उस् अतुस् इति रूपम्। अत्र सकारस्य धातोः सकारस्य षत्वार्थं सूत्रमस्ति। किं सूत्रमस्ति? केन सूत्रेण दन्त्य सकारस्य स्थाने मूर्धन्य शकारादेशो भविष्यति। आदेश प्रत्ययोः इति सूत्रं नात्र प्रवर्तते। कुतः? वस धातोः यः सकारः स न आदेशरूपः सकारः नापि प्रत्ययावयवः सकारः। अयं तु धात्ववयवः अन्त्यः सकारः अस्ति। मूर्धन्यादेः उपदेशे ये धातवः मूर्धन्यादयः सन्ति तेषां तु मूर्धन्यषकारस्य धात्वादेशः सः इति दन्त्यसकारादेशे कृते आदेशरूपः सकारः भवति।
परंतु अयं तु सकारान्तः धातुः वर्तते। अतः सकारस्य षत्वार्थं सूत्रं विहितं शासि वसि घसीनां च इण वर्तते उकारः। तस्मात् परः धात्ववयवः सकारः तस्य षत्वं भवति। तेन रूपाणि भवन्ति ऊषतुः ऊषुः, मध्यम पुरुषे ऊषथुः ऊषा, उत्तम पुरुषे ऊषिव ऊषिमा। तेन रूपाणि जातानि उवास ऊषतुः ऊषुः, उवसिथ उवस्थ ऊषतुः ऊषा, उवास उवस ऊषिव ऊष्मा। लुटि लकारे वस्ता वस्तारौ वस्तारः, वस्तासि वस्तास्थः वस्तास्थ, वस्तास्मि वस्तास्वः वस्तास्मः। लृटि लकारे स्यो प्रत्यये परे धातोः सकारस्य तकारादेशो भवति। केन सूत्रेण? सह स्यार्ध धातुके, सकारादौ आर्धातुके परे सकारस्य स्थाने तकारादेशो भवति। तस्य इति सकारादिः आर्धातुक प्रत्ययः वर्तते। तस्मिन् परे धातु अवयव सकारस्य तकारादेशे रूपं भवति वत्स्यति, वत्स्यतः वत्स्यन्ति, वत्स्यसि वत्स्यथः वत्स्यथ, वत्स्यामि वत्स्यावः वत्स्यामः। आहो निवत्स्यति समं हरिणांगनाभिः। निवत्स्यति, नीति उपसर्ग पूर्वकः प्रयोगः। लोटी वसतु वसतात् वसतां वसन्तु, वस वसतात् वसतं वसत, वसानि वसाव वसाम। लङि अवसत अवसताम् अवसन्, अवसः अवसतम् अवसत, अवसं अवसाव अवसाम। विधिलिंगी वसेत वसेतां वसेयुः, वसेः वसेतं वसेत, वसेयं वसेव वसेम। अग्रे आशीर्लिंगी यासुटः कित्वात्, वचिस्वपि अजादीनां किति इति संप्रसारणं भवति। वकारस्य उकारः संप्रसारणाच्च इति पूर्वरूपे उकारात् परस्य धात्ववयव सकारस्य शाशिवशि घसीनां च इति मूर्धन्यादेशः। तेन रूपाणि भवन्ति उष्यात् उष्यास्ताम् उष्यासु, उष्याः उष्यास्तम् उष्यास्त, उष्यासम् उष्यास्व उष्यास्म। लुङि लकारे अवससीत् धातोः अकारस्य हलन्त लक्षणा वृद्धिः। अवाससीत् सकारे परे धातु अवयव सकारस्य सह स्यार्थ धातुके इति तकारादेशः। किं रूपं भवति? अवात्सीत्। द्विवचने अवासताम् इत्यत्र कार्यद्वयं प्राप्तं। किं किं? झलो झलि इति सकारलोपः प्राप्तः, किंच सह स्यार्थ धातुके इति सकारादौ आर्धातुके सिचि प्रत्यये परे धातु सकारस्य तकारादेशोपि प्राप्तः। तत्र किं भवेत्? पूर्वं किं भवेत्? सकारस्य तकारो भवेत् अथवा झलो झलि इति सिचो लोपो भवेत्। तत्र वक्तव्यं झलो झलि इति त्रिपादी वर्तते। सह स्यार्थ धातुके इति सपाद सप्ताध्यायी वर्तते। सपाद सप्ताध्यायीं प्रति त्रिपादी असिद्धा भवति। अतः झलो झलि इत्यस्य असिद्धत्वात् पूर्वं सकारस्य तकारादेशो भवति, तदनन्तरं झलो झलि इत्यनेन सकारलोपो भवति। अतः रूपं किं भवति? अवात्ताम्। एवं रूपाणि भवन्ति अवात्सीत् अवात्ताम् अवात्सुः अवात्सीः अवात्तम् अवात्त अवात्सम् अवात्स्व अवात्स्म। लृङि अवत्स्यत् अवत्स्यताम् अवत्स्यन् अवत्स्यः अवत्स्यतम् अवत्स्यत अवत्स्यम् अवत्स्याव अवत्स्याम। एवं वस धातोः अपि रूपाणि सर्वाणि निगदितानि। अत्रापि कानिचन रूपाणि सन्ति।
शाशिबशि घसीनां च इति सूत्रम् अत्रैव वर्तते। अस्य सूत्रस्य अर्थः अपि कृतः। इणुकुभ्यां परस्य येषां सस्य शः स्यात् इणुकोः इति सूत्रम् अनुवृत्तम्। अतः अर्थो जातः इणुकुभ्यां परस्य येषाम् अर्थात् शाशिबशि घसीनां त्रयाणां धातूनां सस्य सहेः साडः सः इति सूत्रात् सः इति पदम् अनुवृत्तम्। तस्य अर्थः अस्ति सस्य शः स्यात् अपदान्तस्य मूर्धन्यः इति सूत्रम् अनुवृत्तम्। तेन मूर्धन्यः इत्यस्य अर्थः दन्त्यस्य सकारस्य स्थाने मूर्धन्यः कः शः मूर्धन्य शकारः। रूपाणि तु उक्तानि एव। अत्र रूपाणि लिखितानि लिटि लकारे प्रथम पुरुषैकवचने उवास उषतुः उषुः प्रथम पुरुषे द्विवचने बहुवचने च मध्यम पुरुषैकवचने उवसिथ उवस्थ अग्रे लुटि वस्ता सह स्यार्धातुके इति सूत्रं स्मारयित्वा लिखितं वत्स्यति। लिटि लकारे एकं रूपम् अग्रे आशीर्लिङ्गि उष्यात् संप्रसारणं षत्वं च स्मारयितुम् अग्रे अवात्सीत् अवात्ताम् इति रूपद्वयं लुङि लकारे लिखितं। सर्वाणि रूपाणि निगदितानि। अत्रैव भवतु पाठविरामः। ओम शान्ति शान्ति शान्ति।